भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये। प्रीतिं ललाटे बन्धे बन्धे ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दोषाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धे बन्धे ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दोषाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धे बन्धे ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दोषाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ह्रीं क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धे बन्धे ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दोषाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय। छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वर वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वर वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वर वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात। केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किली किलीं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौतिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं क्रीं क्रीं। ताड्य ताड्य मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताड्य ताड्य मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताड्य ताड्य मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताड्य ताड्य मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय। तो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्रमहिषासुररूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धय बन्धय ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय तो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय। अनेन मन्त्रेण डाकिनी शाकिनी। भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा। ॐ नमो भगवते नरसिंहाय घोररौद्र महिषासुर रूपाय त्रैलोक्यडम्बराय रौद्रक्षेत्रपालाय ॐ ॐ क्रीं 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 ताडय ताडय मोहे मोहे दम्भी दम्भी शोभय शोभय आभि आभि साधय साधय ह्रीं हृदये आं शक्तये प्रीतिं ललाटे बन्धे बन्धे ह्रीं हृदये स्तम्भे स्तम्भे किलि किलिं ह्रीं डाकिनीं प्रच्छादय दो शाकिनीं प्रच्छादय दो भूतं प्रच्छादय दो प्रेतं प्रच्छादय दो ब्रह्मराक्षसं सर्वयोनिं प्रच्छादय दो राक्षसं प्रच्छादय दो सिंहनी पुत्रं प्रच्छादय दो अप्रभूति अधूरि स्वाहा। एते डाकिनी गृहं साधय साधय शाकिनी गृहं साधय साधय अनेन मन्त्रेण डाकिनी शाकिनी भूत प्रेत पिशाचादि पंचवातिक पौत्तिक श्लेष्मिक सन्निपात केशरी डाकिनी ग्रहादि मुंच मुंच स्वाहा। मेरी भक्ति गुरु की शक्ति सुरो मंत्र ईश्वरो वाचा।